श्रीकृष्णाय नमः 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 श्रीकृष्णार्पणमस्तु। भूखण्डं वारणाण्डं परवरविरटं डं पडं पोरुडम्पं डिं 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 डिडिं बन्धहमपि दहमैर्झम्प झम्पैश्च झम्पैः तुल्यास्तुल्यास्तु तुल्याधुमधुमधुमुकैः कुङ्कुमाङ्कैर्कुमाङ्कैर्येतत्ते पूर्णयुक्तं हरः करः पातु मां नारसिंहः भूभृद्भुजङ्गं प्रलयरवरं प्रज्वलज्वालमालं जं कर्जदुर्जं किकचकचकचित्कर्जदुर्जर्जयन्तं भूभागं भोगभागं गगगगगगनं गर्तमृत्युग्रगण्डं स्वच्छं पुच्छं सगच्छं सजजननुतः पातु मां नारसिंहः येनाग्रं गर्जमानं लघु लघुमकरो बालचन्द्रार्कदंष्ट्रो हेमां भोजं सुरोजं जट जट जटिलो जाड्यमानस्तु भीतिः दन्तानां बाधमानं खगटकटवो भोजजानुः सुरेन्द्रो निष्कृत्योऽहं सराज गह गह गहतः पातु मां नारसिंहः शङ्खं चक्रं च चापं परशुमशमिषं शूलपाशङ्कुशास्त्रं बिभ्रन्तं वज्रकेटं हलमुसलगदा कुन्तमृत्युग्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलनदलनिभं हारकेयूरभूषं वन्दे प्रत्येकरूपं परपदनिवसः पातु मां नारसिंहः पादद्वन्द्वं धरित्री कटिविपुलतरो मेरुमध्योढ्वमोरं नाभिब्रह्माण्डसिन्धुः यमपि भवो भूतविद्वत्समेतः
दुश्चक्राकं स्वबाहुं कुलशिनकमुखं चन्द्रसूर्याग्निनेत्रं वक्त्रं वह्निः सुविद्युत्सुरगणविजयः पातु मां नारसिंहः नासाग्रं पीनगण्डं परबलमतनं बद्धकेयूरहारं रौद्रं दंष्ट्राकरालम् अमितगुणगणं कोटिसूर्याग्निनेत्रम् गाम्भीर्यं पिङ्गलाक्षं भ्रुकुटितविमुखं षोडशार्धार्धबाहुं वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः केके नृसिंहाष्टके नरवरसदृशं देवभीत्वं गृहीत्वा देवन्द्यो विप्रदन्दं प्रतिवचनपयायाम्यन प्रत्यनैषीः शापं चापञ्चखड्गं प्रहसितवदनं चक्रचक्रीचकेन ओमित्ये दैत्यनादं प्रकच विविदुषां पातु मां नारसिंहः झं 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 झकारं झष झष झषितं झानुदेशं झकारं हुं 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 हकारं हरितकहसायं दिशे वं वकारम् वं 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 वकारं वदनदलिततं वामपक्षं सुपक्षं लं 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 लकारं लघुवणविजयः पातु मां नारसिंहः भूतप्रेतपिशाचयक्षगणशः देशान्तरोच्चाटना चोरव्याधिमहाज्वरं भयहरं शत्रुक्षयं निश्चयं सन्ध्याकालजपन्तमष्टकमिदं सद्भक्तिपूर्वादिभिः प्रह्लादेव वरो वरस्तु जयिता सत्पूजितां भूतये।